आयु आरोग्य प्रदो नित्यम् अस्माकं वरदो भव। शुभं करतु कल्याणम् आरोग्यं धनसम्पदम् शत्रुबुद्धिविनाशाय द्वीपज्योति नमस्तुते। महान्धकारनाशाय नमस्ते हव्यवाहन। नमः स्वाहा स्वधानाथ ज्ञानदृष्टिप्रदो भव। त्वं ज्योतिस्त्वं रविश्चन्द्र विद्युदग्निश्च तारका सर्वेषां ज्योतिषां ज्योतिर्दीपवल्यै नमो नमः। भो ज्योति ब्रह्मरूपस्त्वम् अन्धकारं विनाशक इमां क्रीता मया पूजा गृह्णते प्रवर्धय। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनां ध्यायेत् सर्वविघ्नोपशान्तये। गणानाथं सरस्वती रविशुक्रो बृहस्पति पञ्चैतां संस्मरे नित्यं वेदवाणी प्रवर्तये। आगमनार्थ्यां तु देवानां गमनार्थं तु रक्षसां कुरु घण्टे वरं नादं देवतास्थानसन्निधौ। नमः दीपस्थदेवताभ्यो नमः। ॐ आपहिष्टेति मन्त्रस्य ॐ सन्वापो धन्वन्या समरसन्तु नुप्याः सन्नः समुद्र्या आपो समरसन्तु गुप्या द्रुपदादीपं मोचानं छिन्नस्नानमलादिवभूतं पवित्रेण भाज्यमापसद्दन्तमयनापहिष्टामयर्भोपस्थानौर्यधातनः महीरणाय दक्षये योभश्रीव समारसस्तस्य भाजयते हनः गतिरीपमातरं तस्मामरङ्गमामं भूयक्षयाय जिन्वतापो जनहितं सत्यं चाभिद्या तपोसद्भ्यो अजायत तत रात्रिरजायत समुद्रार्णवः समुद्रार्णववादोदि संवत्सरो रजायत अहोरात्राणि वेदद्विश्यतोंशतोऽसि सूर्यचन्द्रमसौ धाता चताक्षरा मन्त्रस्य बृहदारण्यकर्षे बृहच्छन्दः ब्रह्मा विष्णु महेश्वरो देवता अस्य बटुधारणे विनियोगः। ॐ त्वं ब्रह्मा त्वं च विष्णु त्वं रुद्रः त्वं प्रजापति त्वमेव भगवानात्मा बटुदेव नमस्तुते। विरिञ्चेनं सात्मन्यो परमेष्णु सर्गज नूत सर्वाणि पापानि सर्वस्वस्तिकरो भव। दर्भाणि सर्वकार्याणि अशुभानि शुभानि च जन्म प्रभीति पापानि नाशने पुण्यदायकम्। वमेतेभ्यो गन्धादिभ्यो नमः गन्धादिभ्यो नमः एतेभ्यो गन्धादिभ्यो नमः। ॐ एते गन्धपुष्पे एते गन्धपुष्पे एतेभ्यो गन्धादिभ्यो नमः। एते गन्धपुष्पे तद्दीपते देवाय श्रीविष्णवे नमः। एते गन्धपुष्पे तत्सम्प्रदानाय नारायणादिभ्यो नमः। ॐ सुसु प्रक्षितोमस्तु श्रीविष्णु पुण्डरीकाक्षं गुणातो। একটু জবা ফুল বা লাল ফুল জাতীয়, ওই লাল ফুল ওখানে আছে। একটা একটা তিল দিয়ে, হ্যাঁ হ্যাঁ রেডি করে নিন সূর্যের। ॐ विवस्वते ब्रह्मन् भास्वते विष्णु तेजसे जगत सवित्रे सूचय सवित्रे कर्मदायिने ह्रां ह्रीं स्वः काश्यपपुत्राय काश्यपगोत्राय छायासंगासहिताय श्री सूर्याय सूर्य भट्टोरकाय सूर्यनारायणाय नमः। ॐ मा कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्दं च हिरण्मयेन सविता रथेन देवो याति भुवनानि वस्यन्ता। ॐ विनतातनयो देव कर्मसाक्षी सुरेश्वर सप्तश्वो सप्तरज्जुष्व अरुणं मे प्रसीदतु। ॐ आदित्यस्यो नमस्कारं ये कुर्वन्ति दिने दिने जन्मकोटिसहस्रेषु दारिद्र्यं नोपजायते। ॐ उदयगिरिनिवासं तप्तहेमं प्रकाशं तिमिरपटलहन्तारं सर्वलोकैकचक्षु गगनतलविहारी बान्धवी पद्मिनीनां सदहतु मम पापं भास्करत्वं नमामि। जवाकुसुमसङ्काशं काश्यपेयं महाद्वतिं ध्वन्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ सूर्यनारायणाय नमः। स्वस्ति। ॐ कर्तव्येषु एषु शुभ मन्दिर प्रतिष्ठाकर्मणि नम ब्राह्मण पुण्याहं भवन्तु ब्रुवन्तु नम ब्राह्मण पुण्याहं भवन्तु ब्रुवन्तु नम ब्राह्मण पुण्याहं भवन्तु ब्रुवन्तु। ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वभूतानि जातवेद पुनीहि मामं पुण्याहं पुण्याहं पुण्याहम्। ॐ कर्तव्येषु एषु शुभ मन्दिर प्रतिष्ठाकर्मणि ॐ ब्राह्मण स्वस्तेति भवन्तु ब्रुवन्तु ॐ ब्राह्मण स्वस्तेति भवन्तु ब्रुवन्तु ॐ ब्राह्मण स्वस्तेति भवन्तु ब्रुवन्तु। ॐ स्वस्ति न इन्द्र विधस्रवाः स्वस्ति नः विश्ववीराः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ स्वस्ति ॐ स्वस्ति ॐ स्वस्ति। ॐ कर्तव्येषु एषु शुभ मन्दिर प्रतिष्ठा कर्मसु ॐ ब्राह्मण ऋद्धिं भवन्तु ब्रुवन्तु ॐ ब्राह्मण ऋद्धिं भवन्तु ब्रुवन्तु ॐ ब्राह्मण ऋद्धिं भवन्तु ब्रुवन्तु। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमास्वभिर्यत्राः स्थिरैरङ्गैः सृष्टवागुंसस्थानोभिर्यसेमहि देवहितं यदायुः। स्वस्ति। ॐ कर्मणिद्यताम् ॐ कर्मणिद्यताम् ॐ कर्मणिद्यताम्। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममः अस्ति न इन्द्रो विदस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहदस्वामरुतः वृष्णिमातरः सुभय्यावानो विदथे भुजग्मयः अग्निर्युभामनवः सूरचक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं तस्मैमाक्षभिर्यत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिर्व्यासेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देव यत्रा न शक्राजरन्तनूनां पुत्रासो यत्रः पितरो भवन्ति मानो मध्यारेखत युगन्तोः अदितिर्दौरदितिर्मन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर् जातमदितिर्जनित्वं नः यतो यतः समीहसे ततो न अभयं गुरु षण्णः कुरु प्रजाभ्यो भयं न वासुभ्यः। स्वस्ति एवमस्तु विज्ञापयमुचितां भो ब्राह्मणेभ्यो राज्ञां भवतु शान्तिः शान्तिर्भवतु। जनित्यादितारवार नक्षत्र गृहतिथि योगराशिकरणानाम् अमृतो योगस्तु एकराशिस्तेषु सुफलदायिनो भवन्तु। नीलाकाशं ब्राह्म्यं शासनमस्थाय कल्पद्धं ह्य सन्निधिं ओमयमारम्भाय शुभाय भवतो। একটু গন্ধ পুষ্প দিয়ে পূজা করে নিন। ইষ্ট ইষ্ট যা আছে আপনার যা মত মতো পূজা করুন। दिक्पालेभ्यो नमः। एते गन्धपुष्पे ॐ मत्स्यादि दशावतारेभ्यो नमः। एते गन्धपुष्पे ॐ काल्यादि दशमहाविद्येभ्यो नमः। एते गन्धपुष्पे ॐ सर्वेभ्यो देवेभ्यो ইষ্ট ইষ্ট যা আছে এখানে দেবতারা যা আছে সবার সবার পুজো করুন। ॐ दयं शुक्लब्जिदी नेत्रं दिवजं गुरुं शीताम्बरपरिधानं शीतमल्लानुलेपनं पराभयकरं शान्तं करुणमय विग्रहं भवनबलल्लधारिण्णैलहितङ्गविग्रहं स्मरेण सुप्रसन्नेन साधकाभीष्टदायकम् ॐ सच्चिदानन्दरूपाय सद्गुरुदेवाय नमः। एतत्पदं श्रीगुरवे नमः। एतत्पदं श्रीगुरवे नमः। एतत्पदं श्रीगुरवे नमः। ॐ। লাল চন্দন পাওনি না? বগলামুখী একটু পঞ্চপূজা হয়ে তোমার গন্ধপুষ্পে একটু পূজা, শুধু গন্ধপুষ্প দিয়ে বগলামুখী। এই যে। এই সচন্দন সংকল্প একটু খুশি। ওম বিষ্ণু বিষ্ণু ওম তৎসতদ্। বিষ্ণু শ্রী বিষ্ণু পরমাত্মনে ব্রহ্মণ দ্বিতীয় পরার্ধে সপ্তমে শ্রী শ্বেতবরাহ কল্পে বৈবস্বতে মন্বন্তরে অষ্টাবিংশতিতমে কলিযুগে কলি প্রথমচরণে ভূলোকে भारतवर्षे भारतखण्डे आर्यावर्तान्तर्गतप्रदेशे पुण्यप्रदेशे बङ्गदेशे कालिकाक्षेत्रे दक्षिणेश्वर नाम स्थानके एवं पुण्य दक्षिणेश्वर नाम पुण्यस्थानके एवं मासानां मासोत्तमे उत्तममासे आषाढमासि शुक्ले पक्षे दशम्यां तिथौ गोत्र श्री श्री वास्तुदेवता प्रीतिकामनया अद्य वास्तुदेवता प्रीत्यार्थं देववास्तु प्रतिष्ठा कर्माहं करिष्ये। ओम अभिघ्नमस्तु। ॐ जाग्रतो दूरमुदैति दैवं तत्सुप्तस्य तथैवैतिं धूराङ्गमन्योतिगन्योतिरीगन्धन्वे मणः शिवसङ्कल्पमस्तु। পারলে আমারই নিচে থেকে খায় না। नारायण बरोबर साधु संताम ओम साधु मानस्ताम ओम सद्दमस अर्चयिष्याम भवन्त एष बन्ध फूल टूल निয়ে ओम एतानि ओम एष गन्ध ओम भगवते यज्ञेश्वराय नारायणाय श्री विष्णवे नमः। দিন সামনে আবার एतत् सचन्दन पुष्पं भगवते यज्ञेश्वराय नारायणाय श्री विष्णवे नमः। एतौ धूपदीपो यज्ञेश्वराय नारायणाय श्री विष्णवे नमः। भागनैवेद्यं यज्ञेश्वराय नारायणाय श्री विष्णवे नमः। पुष्पाञ्जलिपुष्पं यज्ञेश्वराय नारायणाय श्री विष्णवे नमः। একটু হাতে হাতে চালিয়ে নিন। বিষ্ণুম তৎসদ্য হাতে হাতে চালিয়ে নিন, মুখ করে মাটির উপরে রাখুন। বিষ্ণুম তৎসদ্য পুণ্যানি आषाढमासि शुक्ले पक्षे दशम्यां तिथौ परब्रह्मगोत्रस्य श्री परब्रह्मगोत्र तारानन्द तीर्थनाथ संकल्पकृत देववास्तु प्रतिष्ठा कर्मणि कर्मङ्गीभूत आचार्य कर्मकरणाय भगवते नारायण भवतो महं वृणे। अमृतस्मि। ओम आचार्यस्तु यथा सर्गे शक्रादीनां बृहस्पति तथा त्वं मम यज्ञेषु आचार्य भव सुव्रते। साक्षात् धर्मस्य मूर्तिभ्य कुतेभ्य सर्वसंस्कृतै गुरुभ्यो सर्ववर्णानां ब्राह्मणेभ्यो नमो नमः। सशङ्खं सचक्रं सकिरीट कुण्डलं सपीत वस्त्रं सरसीरु हेक्षणं सहार वक्ष स्थलशोभि कौस्तुभं नमामि विष्णु शिरसा चतुर्भुजं। নারায়ণকে সর্বকর্মের একটু গুরুর একটু গুরুদেবের উদ্দেশ্যে কিছু একটু দানা দিয়ে রাখতে হবে। একটা ধুতি দিয়ে ওখান থেকে। বাবা একটা ধুতি।